परिश्रान्तं समरे चिन्तया स्थितम् रावणं च अग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुम् अभ्यागतो रणम् उपगम्य अब्रवीद् रामम् अगस्त्यो भगवान् तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसे आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपन् नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनम् उत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाकार ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्य खगपूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः वश्मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरः तपनो आहस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः घनवृष्टिर्पां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरिरे पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मः प्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः प्रमौघ्राय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघनाय रुचिये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः आयत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु
चैवाग्निहोत्रं चरं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं वितक्तिपुरिकं जत्वा ऋभृषु विजयिष्यसि तस्मिन् क्षरे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोदस्तो जगामि सायकागतम् अल्लच्छित्रुक्त्वा वहतो नष्टशूरो भवत्तरा कारयामासु स्वप्नीतो राघवः प्रयगात्मवान् आदित्यं वीक्षतबुद्धोरं विरमहर्षुभवात्मवान् विराजन्य शुचिर्भूत्वा तनुरादाय वीर्यवान् रावणं प्रेक्षरिष्टात्मा जयार्थं समुपागतम् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहृष्यमाणः निश्चरपतिसंक्षयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति।